दशमस्कन्धः अथ द्व्यशीतितमोऽध्यायः 82nd chapter रागं कल्याणी श्रीशुक उवाच अतैकता द्वारवत्यां वसतो रामकृष्णयोः सूर्योपरागस्तु महान् आसीत् कल्पक्षये यथा तं ज्ञात्वा मनुजा राजन् पुरस्तादेव सर्वदः समन्तपञ्चकं क्षेत्रं ययुश्रेयो विदित्सया निक्षत्रिया महीं कुर्वन् रामशस्त्रवृदाम्बरः नृपाणामृतिरोधेन यत्र चक्रे महाघ्रदान् ईजे जगवान् रामः यत्र स्पृष्टोऽपि कर्मणा लोकस्य ग्राहयन्नीशो एतान्योघापनुत्तये महत्यां तीर्थयात्रायां तत्रागन् भारती प्रजाः दृष्टयश्च तथा क्रूर वसुदेवाहुकादयः ययुर्भारतक्षेत्रं स्वमघं क्षपैष्टवः गदप्रद्युम्न साम्बाद्याः सुचन्द्रशुकसारणैः आस्ते निरुद्धो रक्षायां कृतवर्मा च यूतपः ते रतैः देवदिष्ट्या वैः येश्च तरलप्लवैः गजैर्न दद्भिः अभ्राभ्रैः नृभिर्विद्याधरद्युभिः यरोचन्त महातेजाः पति काञ्चनमालिनः दिव्यस्रग्वस्त्रसन्नागाः कलत्रैः केचरा इव तत्र स्नात्वा महाभागा उपोष्य सुसमाहिताः ब्राह्मणेभ्यो ददुर्धेनुर्वासस्रगुप्पमालिनीः रामहृदेषु विधिवत् पुनरापुत्य वृष्णयः ददुस्वर्णं द्विजाग्रेभ्यः कृष्णेनो भक्तिरस्मृति स्वयं च तद् अनुज्ञाता वृष्णय कृष्णदेवताः भुक्त्वोपविविशुकामं स्निग्धच्छायां कृपाङ्घ्रिषु तत्र गतान्ते ददृशुः सुहृत्सम्बन्धिनो नृपान् मत्स्योशीनरकः कौसल्य विदर्भ कुरु सञ्जयान् काम्बोज कैकयान् मद्रान् कुन्तीनानर्तकेरलान् अन्यान् चैवात्मपक्षीयान् परांश्च शतशो नृप नन्दादीन् सुहृदो गोपान् गोपीश्चोत्कण्ठिताचिरम् अन्योन सन्दर्शन हर्षरङ्घसा प्रोत्पुल्लहृत् वक्त्रसरोरुह श्रियः आश्लिष्य गाढम् नयने स्रवज्जला हृष्यत्वचोरुद्धगिरो ययुर्मुदम् स्त्रियश्च सन्दीक्ष्य मितोऽति सौहृदस्मिताम् अलापाङ्गदशोभिरेभिरे स्तनैः स्तनान् कुङ्कुम पङ्करूषितान् निगत्य दोर्भिः प्रणयाश्रुलोचनाः ततोऽपि वाद्यते वृद्धान् यविष्टैरभिवादिताः स्वागतं कुशलं पृष्ट्वा कृष्णगदाविदः प्रदा भ्रातॄन् स्वस्मिन् वीक्ष्य तत्पुत्रान् पितरोऽपि भ्रातृपत्नीर्मुकुन्दं च जहो सङ्कतया शुचः कुन्त्युवाच आर्यभ्रातरहं मन्ये आत्मानं कृताशिषम् यद्वा आपत्सु मद्वार्ता नानुस्मरत सप्तमाः सुहृदोऽन्यातयः पुत्रा भ्रातरः पितरावपि नानुस्मरन्ति स्वजनं यस्य दैवं मदक्षिणं वसुदेव उवाच अम्बम् अस्मानसूयेतादैव क्रीडनकान् नरान् ईशस्य हि विषये लोकः कुरुते कार्यते अथवा कंस प्रपातिता प्रप्तापिता सर्वे वयं याता दिशं दिशम् एतर्ह्येव पुनस्तानं दैवेनासादिता स्वसः श्रीशुक उवाच वसुदेव उग्रसेनाद्यैः यदुभिस्ते अक्षितार्पाः आसन्नच्युतसन्दर्श परमानन्दनिर्वृताः भीष्मो द्रोणोऽम्बिका पुत्रः गान्धारी ससुता तदा सदा पाण्डवा कुन्ती सृञ्जयो विदुरकृपः कुन्तिभोजो विराटश्च भीष्मको नग्नजिन्महान् पुरुषित्रुपदः शल्यः दृष्टकेतुः सकाशिराट दमघोषो विशालाक्षो मैथिलो मद्रकेकयाओ युधामन्युः सुशर्मा च ससुता बाक्लिकादयः राजानो ये च राजेन्द्र युधिष्ठिरमनुव्रताः श्रीनिकेतं वपुःशौरेः सस्त्रीकं वीक्ष्य विस्मिताः अत ते रामकृष्णाभ्यां सम्यक् प्राप्त समर्हणाः प्रशशंसुर्मुदा युक्ता वृष्टीन् कृष्णपरिग्रहान् अहो भोजपते यूयं जन्मभाजोनुनामिक यत् पश्यता सकृत्कृष्णं दुर्दर्शम् अपि योगिनां यद्विश्रुतिः श्रुतिनुते रमलं पुनाते पादावने जनपयश्च वचश्च शास्त्रम् भूकालवर्जितमघापि यदङ्घ्रिपत्पस्पर्शोत शक्ति अभिवर्षति नोऽखिलार्थान् तद्दर्शन स्पर्शनानुपत प्रजल्पशय्यासनाशन
स यौनस पिण्डबन्धः येषां गृहे निरयवर्त्मनिवर्तता स्वर्गापवर्गविरमः स्वयमास विष्णुः श्रीशुकोवाच नन्दस्तत्र यदून् प्राप्तान् ज्ञात्वा कृष्णपुरोगमान् तत्रागमत्कृतो गोपैः अन्नस्तातैः दिदीक्षया तं दृष्ट्वा विष्टयो हृष्टाः तन्वः प्राणविभूतिताः परिशश्वजिरे गाढं चिरदर्शनकातराः वसुदेवः परिष्वज्य सम्प्रीतः प्रेम विह्वलः स्मरन् कंसकृतान् क्लेशान् पुत्रन्यासं च गोकुले कृष्णरामौ परिष्वज्य पितरौ अभिवाद्य च न किञ्चिन्नोचतः प्रेम्णा गात्राश्रुकण्ठौ कुरुद्वः तौ आत्मासनमारोप्य बाहुभ्यां परिरभ्य च यशोदा च महाभागा सुतो विजगतुः रोहिणी देवकी शाद परिष्वज्य व्रजेश्वरी स्मरन्त्यौ तत्कृता मैत्री बाष्पकण्ठ्यौ समुचतुः का विस्मरेत वा मैत्रीमनिवृत्ता व्रजेश्वरी अवाप्याप्यैन्द्रमैश्वर्यं यस्या न इह प्रतिक्रिया एतावदिष्टपितरौ युवयोस्म पित्रोः सम्प्रीडनाभ्युदय पोषण पालनानि प्राप्यो शतुर्भवति पक्ष्मः तद्वदक्ष्णोः न्यस्ताव कुत्र च भयौ न सता परस्वः श्रीशुकोवाच गोप्यश्च कृष्णमुपलभ्य शिरादभीष्टं यत्प्रेक्षणे ददृशु पक्ष्मकृतं शपन्ति दृग्भृदीकृतमलं परिरभ्य सर्वाः तद्भावमापुरपि नित्ययुजां दुरापं भगवान् तां तथा भूता विविक्त उपसङ्गतः आश्लिष्यानामयं पृष्ट्वा प्रहसन्निदमब्रवीत् अपि स्मरतनः सख्यः स्वानाम् अर्थचिकीर्षया गताश्चिरायितान् शत्रुपक्षक्षपणवे चेतसः अप्यवध्यायथास्मान् स्विद् अकृतज्ञा विशङ्कया नूनं भूतानि भगवान् युनक्ति वियुनक्ति च वायुरता घनानीकं तृणं तूलं रजांसि च संयोज्य क्षिपते भूयः तथा भूतानि भूतकृत् मयि भक्तर्हि भूतानाम् अमृतत्वाय कल्पते दिष्ट्यायदासीत् मत्स्नेहो भवती नामदापनः अहं हि सर्वभूतानामादिरन्तोऽन्तरं बहिः भौतिकानां यदा कम्बा भूर्वायुः ज्योतिरङ्गणाः एवं ह्येतानि भूतानि भूतेषु आत्मात्मना ततः उभयं मय्यतपरे पश्चात्ताभातमक्षरे श्रीशुकोवाच अध्यात्मशिक्षया गोप्य एवं कृष्णेन शिक्षिताः तद् अनुस्मरणध्वस्त जीवकोशाः तमध्यगन् आहुश्चते नलिननाभपदारविन्दं योगेश्वरैर्हृदि विचिन्त्य मगादबोधैः संसारकूपपतितोत्तरणावलम्बं गेहञ्जुषामपि मनस्युदीयात् सदा नः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे वृष्टिकोपसङ्गमो नाम 82तमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।